हरे नमः इव केवलम्। हरे नमः इव केवलम्। कलौ नास्ति एव नास्ति एव नास्ति एव गतिरेयतम्। हरे नमः इव केवलम्। कलौ नास्ति एव नास्ति एव नास्ति एव गतिरेयतम्। हरे नमः इव केवलम्। कलौ नास्ति एव नास्ति एव नास्ति एव गतिरेयतम्। हरे नमः इव केवलम्। कलौ नास्ति एव नास्ति एव नास्ति एव गतिरेयतम्। हरे नमः इव केवलम्। कलौ